श्रीगुरुभ्यो नमः। हरिः ओम्। अगजाननपद्मार्कं गजाननमहर्निशम् अनेकदं तं भक्तानां एकदन्तमुपास्महे। भगवत्पादपादाब्ज पांसवः सन्तु सन्ततम् अपारासार संसार सागरोत्तारसेतवः। श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादं शङ्करं लोकशङ्करं। वन्दे तं सच्चिदानन्दं यतिवर्यं महामतिं वेदवेदान्तसारज्ञं सद्गुरुं प्रणतोऽस्म्यहं श्रीगुरुं प्रणतोऽस्म्यहम्। सदाहं सम्प्रदायज्ञं संयमीन्द्रं सदाश्रयं सद्गुरुं सच्चिदानन्दं सदाचारं समाश्रये। श्रीमच्छङ्कर भगवत्पूज्यपादमहासद्गुरुभ्यो नमः। श्री श्री सच्चिदानन्देन्द्र सरस्वती सद्गुरुपादुकाभ्यां नमः। नमो नमः शङ्करपादुकाभ्याम्। ॐ शान्ति शान्ति शान्तिः। भोः शङ्करभानुवीक्षकाः सर्वेषां युष्माकम् अस्य कार्यक्रमस्य हार्दं सुस्वागतम्। अस्मिन् दिने अहं गीर्वाणभाषायां देवभाषायां संस्कृतभाषायाम् उपन्यासं कर्तुम् इच्छामि, चिकीर्ष्यामि। कुत इति चेत् अनेके वीक्षकाः संस्कृतभाषायाम् एकं प्रवचनं कुर्वन्तु भवन्तः इति अनेकशः प्रार्थितवन्तः। तेषां प्रार्थनानुगुण्येन अहम् अस्मिन् दिने गीर्वाणभाषायां शङ्करभानु चानल् मध्ये उपन्यासं कर्तुमिच्छामि। विषयस्तु ब्रह्मशब्दस्य महिमा। गीर्वाणभाषायां लक्षशः शब्दाः विराजन्ते। तेषु शब्देषु मध्ये अन्यतमः अयं शब्दः ब्रह्मशब्दः। ब्रह्मशब्दस्य कति अर्थाः सन्ति? ब्रह्मशब्दस्य कः विशेषः, को वा महिमा इति विषयमधिकृत्य किञ्चित् वक्तुमिच्छामि। अमरकोशे अमरसिंहस्य कृतिः अमरकोशग्रन्थः। तस्मिन् अमरकोशे सः अमरसिंहः एकं श्लोकं वदति। किमिति? वेदस्तत्त्वं तपो ब्रह्म ब्रह्मा विप्रः प्रजापतिः। अमरकोश पाठनसमये मम परमपूज्याः सद्गुरुवरेण्याः श्री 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 सच्चिदानन्देन्द्र सरस्वती स्वामिनः इमं श्लोकं पाठयित्वा अर्थञ्च उक्तवन्तः। वेदः तत्त्वं तपः ब्रह्मा विप्रः प्रजापतिः। ब्रह्मशब्दस्य नपुंसकलिङ्गे पुल्लिङ्गे च रूपाणि सन्ति। नकारान्तः नपुंसकलिङ्गः ब्रह्मन् शब्दः
ಬ್ರಹ್ಮ ಬ್ರಹ್ಮಣಿ ಬ್ರಹ್ಮಾಣಿ ಬ್ರಹ್ಮನ್ ಬ್ರಹ್ಮಣಿ ಬ್ರಹ್ಮಾಣಿ ಬ್ರಹ್ಮ ಬ್ರಹ್ಮಣಿ ಬ್ರಹ್ಮಾಣಿ ಬ್ರಹ್ಮಣ ಬ್ರಹ್ಮಭ್ಯಾಂ ಬ್ರಹ್ಮಭಿಃ ಬ್ರಹ್ಮಣೇ ಬ್ರಹ್ಮಭ್ಯಾಂ ಬ್ರಹ್ಮಭ್ಯಃ ಬ್ರಹ್ಮಣಃ ಬ್ರಹ್ಮಭ್ಯಾಂ ಬ್ರಹ್ಮಭ್ಯಃ ಬ್ರಹ್ಮಣಃ ಬ್ರಹ್ಮಣೋಃ ಬ್ರಹ್ಮಣಾಂ ಬ್ರಹ್ಮಣಿ ಬ್ರಹ್ಮಣೋಃ ಬ್ರಹ್ಮಸು इति नपुंसकलिङ्गे ब्रह्मणशब्दस्य 24 रूपाणि भवन्ति। एतेषां रूपाणां नामधेयं पदानि इति। एकस्मात् ब्रह्मन् शब्दात् नपुंसकलिङ्गात् व्युत्पन्नानि 24 रूपाणि 24 पदानि भवन्ति। तथा च ब्रह्मण शब्दः पुल्लिङ्गे अपि वर्तते इति अमरकोशकारः वदति। वेदस्तत्त्वं तपो ब्रह्म नपुंसकलिङ्गे ब्रह्मा विप्रः प्रजापतिः। ब्रह्मण शब्दस्य पुल्लिङ्गे अपि रूपाणि सन्ति। कथं भवन्ति रूपाणि? नकारान्तः पुल्लिङ्गः ब्रह्मन् शब्दः ब्रह्मा ब्रह्माणो ब्रह्माणः हे ब्रह्मन् हे ब्रह्माणो हे ब्रह्माणः ब्रह्माणं ब्रह्माणौ ब्रह्मणः ब्रह्मण ब्रह्मभ्यां ब्रह्मभिः ब्रह्मणे ब्रह्मभ्यां ब्रह्मभ्यः ब्रह्मणः ब्रह्मभ्यां ब्रह्मभ्यः ब्रह्मणः ब्रह्मणोः ब्रह्मणां ब्रह्मणि ब्रह्मणोः ब्रह्मसु इति रूपाणि। अत्र विशेषः नपुंसकलिङ्गे पुल्लिङ्गे च तृतीया विभक्तिमारभ्य सप्तमी विभक्तिपर्यन्तं सर्वाणि रूपाणि समानि भवतः। इदानीं ब्रह्मशब्दस्य 5 अर्थाः सन्ति। नपुंसकलिङ्गे सति 3 अर्थाः अर्थत्रयम्। पुल्लिङ्गे सति अर्थद्वयमिति तस्य वाक्यस्य अर्थः। कस्य वाक्यस्य? वेदस्तत्त्वं तपो ब्रह्म। तत्र ब्रह्म इति दैर्घ्यं मास्तु। वेदः तत्त्वं तपः इति 3 अर्थाः भवन्ति। कदा? नपुंसकलिङ्गे सति ब्रह्मा विप्रः प्रजापतिः। इदानीं पुल्लिङ्गे सति ब्रह्मा इति रूपाणि। तदा विप्रः ब्राह्मणः प्रजापतिः हिरण्यगर्भः इति 2 अर्थौ सम्भवतः इति वदति। तस्य अर्थस्य विवरणं यच्छामि। वेदेषु वेदान्तेषु पुराणेषु आगमेषु सर्वत्रापि ब्रह्मशब्दः व्यापकः। ब्रह्मशब्दं विना वेदाः न सन्ति। ब्रह्मशब्दं विना वेदान्ताः न सन्ति। ब्रह्मशब्दं विना पुराणानि न सन्ति। ब्रह्मशब्दं विना आगमशास्त्राणि न विद्यन्ते। सर्वेषु शास्त्रेषु सर्वेषु दर्शनेषु सर्वेषु संस्कृतग्रन्थेषु ब्रह्मशब्दः सर्वत्र विराजते। अतएव ब्रह्मशब्दस्य अर्थः सम्यक् ज्ञातव्यः। प्रप्रथमतः ब्रह्मशब्दस्य नपुंसकलिङ्गे वेदः इत्यर्थं भवति। कुत्र? ब्रह्मयज्ञः। 5 यज्ञेषु मध्ये अन्यतमः यज्ञः ब्रह्मयज्ञः। देवयज्ञः, पितृयज्ञः, ब्रह्मयज्ञः, मनुष्ययज्ञः, भूतयज्ञः इति 5 यज्ञाः सन्ति। तेषु 5 यज्ञेषु मध्ये एकः ब्रह्मयज्ञः। अत्र ब्रह्मशब्दस्य कोऽर्थः? वेदाध्ययनमित्यर्थः। प्रतिदिनं
अवश्यं ब्राह्मणेन ब्रह्मयज्ञः अनुष्ठातव्यः ब्रह्मयज्ञेन अनुष्ठितेन सर्वाणि पापानि विधूयन्ते इति शास्त्रस्य सन्देशः। तथा च ब्रह्मोपदेशः उपनयनमिति वदन्ति। उपनयनं तत्र ब्रह्मोपदेशः ब्रह्मणः वेदस्य उपदेशः ब्रह्मोपदेशः। अत्र ब्रह्मयज्ञः इत्यत्र ब्रह्मोपदेशः इत्यत्र च ब्रह्मशब्दस्य वेदः इत्यर्थः। तत्त्वं द्वितीयः अर्थः। ब्रह्मशब्दस्य ब्रह्मन् शब्दस्य नपुंसकलिङ्गे प्रथमः अर्थः वेदः, द्वितीयस्तु अर्थः परं ब्रह्म, सत्यं ज्ञानमनन्तं ब्रह्म इति वक्तव्यम्। अनेके वैदिकाः विद्वांसः सत्यं ज्ञानमनन्तं ब्रह्म इति वदन्ति। सः अशुद्धः पाठः। सत्यं ब्रह्म, ज्ञानं ब्रह्म, अनन्तं ब्रह्म। वेदान्तेषु परस्य ब्रह्मणः तत्त्वं विस्तरशः प्रतिपादितमस्ति। ईशाकेन कठ मुण्डक प्रश्न माण्डूक्य ऐतरेय तैत्तिरीय छान्दोग्य बृहदारण्यक श्वेताश्वतर कौशीतकी इत्यादिषु सर्वेषु वेदान्तेषु ब्रह्मशब्दः अनेकशः अनेकत्र उपयुक्तः दृश्यते। तत्र तत्त्वं परं ब्रह्म, ब्रह्मशब्दस्य द्वितीयः अर्थः परं ब्रह्म इति। कीदृशं परं ब्रह्म? प्रत्यस्तमित सर्वविशेषं प्रत्यस्तमित अशेषविशेषं परं ब्रह्म, सर्वात्मभूतं परं ब्रह्म, सर्वेषां प्रत्यगात्मभूतं परं ब्रह्म, प्रकाशस्वरूपं परं ब्रह्म। अस्य परस्य ब्रह्मणः पञ्चलक्षणानि इति भगवत्पादाः शङ्कराचार्याः स्वीय भाष्येषु ग्रन्थेषु वदन्ति। कानि तानि पञ्चविशेषणानि? निर्विशेषं ब्रह्म, निर्गुणं ब्रह्म, निरुपाधिकं ब्रह्म, निरवयवं ब्रह्म, निष्प्रपञ्चं च ब्रह्म। ब्रह्म नाम रूप गुण धर्मरहितं तत्त्वम्। इदमेव ब्रह्म जगतः अभिन्न निमित्तोपादान कारणमस्ति इति भगवान् वेदांत सूत्रकारः बादरायणाचार्यः वदति। प्रकृतिश्च प्रतिज्ञा दृष्टान्तानुपरोधात् इत्यत्र सूत्रे वर्तते। अत्र जन्माद्यस्य यतः अथातो ब्रह्म जिज्ञासा इदं सूत्रं प्रथमं सूत्रम् अथातो ब्रह्म जिज्ञासा इति। अत्र ब्रह्मशब्देन तत्त्वं ग्राह्यं, ब्रह्मशब्देन निर्गुणं सच्चिदानन्दस्वरूपं नित्यशुद्धं नित्यबुद्धं नित्यमुक्तं परं ब्रह्म स्वीकार्यं। ब्रह्मविद्या इत्यत्र ब्रह्मणो विद्या ब्रह्मविद्या। ब्रह्मनिष्ठः शङ्कर भगवत्पूज्यपादाचार्याः ब्रह्मनिष्ठाः। भगवान् रमणः महर्षिः ब्रह्मनिष्ठः। परमपूज्याः श्री श्री सच्चिदानन्देन्द्र सरस्वती स्वामिनः ब्रह्मनिष्ठाः इत्यत्र ब्रह्मनिष्ठाः इत्युक्ते ब्रह्मणि निष्ठाः। ब्रह्म आत्मत्वेन ये जानन्ति ते ब्रह्मनिष्ठाः। एवं वेदस्तत्त्वं तपो ब्रह्म तत्त्वं तत्त्वमित्यत्र प्रप्रथमतः परं ब्रह्म इति ज्ञातम्। वेदस्तत्त्वं तपो ब्रह्म ब्रह्मा विप्रः प्रजापतिः इति। अत्र तत्त्वं नाम परिशुद्धं निर्गुणं सर्वप्रपञ्चस्यापि कारणभूतं ब्रह्म इत्यर्थः। तथा वेदः तत्त्वं तपः। ब्रह्मशब्दस्य तृतीयः अर्थः
तपः तपसा ब्रह्म विजिज्ञासस्व तथा च ब्रह्मचर्यव्रतं ये ब्रह्मचारिणः सन्ति नैष्ठिकब्रह्मचारिणः तेषां किं व्रतं तपः एव व्रतं सद्गुरुसेवा तपः वेदाध्ययनं तपः सदाचारस्तपः संध्यानुष्ठानं तपः पूजा तपः तत्र ब्रह्मशब्दस्य तपः इत्यर्थः ये ब्रह्मचारिणः सर्वदा गुरुसेवां कुर्वन्तः तेषां जीवनं यापयन्ति तेषां नामधेयं ब्रह्मचारिणः ब्रह्मचारी इत्यत्र तपस्वी इत्यर्थः तथा च वेदः तत्त्वं तपः ब्रह्म इति नपुंसकलिङ्गे ब्रह्मशब्दस्य त्रयः अर्थाः सम्पन्नः तथा च पुल्लिङ्गे ब्रह्मा विप्रः प्रजापतिः विप्रः ब्राह्मणः इत्यर्थः ब्राह्मणार्थे अपि ब्रह्मन् शब्दः पुल्लिङ्गे वर्तते कुत्र ब्रह्माराधनं ब्रह्मभोजनं ब्रह्मदक्षिणा तथा च यज्ञे अध्वर्युः होता उद्गाता ब्रह्मा तत्र ब्रह्मा इत्युक्ते ब्राह्मणोत्तमः इत्यर्थः ब्रह्मभोजनं कर्तव्यम् इत्यत्र ब्राह्मणेभ्यः भोजनं दातव्यमित्यर्थः एवं ब्रह्मन् शब्दस्य पुल्लिङ्गे सति प्रथमः अर्थः विप्राः ब्राह्मणाः इति तथा च प्रजापतिः प्रजापतिः इत्यर्थेपि ब्रह्मन् शब्दः प्रयुज्यते कथं ब्रह्मोपासनं कर्तव्यं ब्रह्मोपासनं नाम हिरण्यगर्भोपासनमित्यर्थः ये प्रणवोपासकाः ते मरणानन्तरं ब्रह्मलोकं गच्छन्ति ब्रह्मलोकं गच्छन्ति इत्युक्ते परं ब्रह्म गच्छन्ति इति नार्थः तथा च ते तपः लोकं गच्छन्ति इत्यपि नार्थः किन्तु ब्रह्मणः लोकं यत्र ब्रह्मा विराजते ज्ञानमप्रतिगम्यस्य वैराग्यञ्च जगत्पतेः ऐश्वर्यञ्चैव धर्मश्च सह सिद्धं चतुष्टयम् इति यस्य ब्रह्मणः एवं सहसिद्धं चतुष्टयं विद्यते तादृशस्य हिरण्यगर्भाक्षस्य ब्रह्मणः लोकः ब्रह्मलोकः तथा ब्रह्मसृष्टिः अयं प्रपञ्चः ब्रह्मसृष्टिः इत्यत्र ब्रह्मणः सृष्टिः ब्रह्मा प्रपञ्चं सृजति विष्णुः प्रपञ्चं रक्षति शिवः प्रपञ्चं लयं करोति इति वदामः तत्र ब्रह्मसृष्टिः इत्यत्र ब्रह्मणः सृष्टिः ब्रह्मणा सृष्टिः ब्रह्मसृष्टिः अत्र ब्रह्मशब्दस्य हिरण्यगर्भः प्रजापतिः विराट्पुरुषः इत्यर्थः तथा च ब्रह्मलिखितं प्रारब्धमिति वदन्ति मम ब्रह्मलिखितमेतत् हरिणापि हरेणापि ब्रह्मणापि सुरैरपि ललाटलिखिता लेखा परिमाष्टुं न शक्यते इति वदन्ति तत्र ब्रह्मलेखः परिमाष्टुं न शक्यते इत्यर्थः अत्र ब्रह्मलेखः ब्रह्मलिखितम् इत्यत्र ब्रह्मशब्दस्य हिरण्यगर्भः इत्यर्थः एवम् एकस्य ब्रह्मशब्दस्य पञ्च अर्थाः विद्यन्ते सन्दर्भानुगुणेन यत्र यत्र यः यः सन्दर्भः विद्यते तं तं सन्दर्भं दृष्ट्वा तत्र अर्थः ज्ञातव्यः इति अस्मद्गुरवः परमपूज्याः श्री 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 सच्चिदानन्देन्द्र सरस्वती स्वामिनः वदन्ति स्म अयं ब्रह्मशब्दः कस्मात् धातोः व्युत्पन्नः इति पृष्टे बृहब्रीहि वृद्धौ इति धातु
ब्रह्मते ब्रह्मेते ब्रह्मन्ते इति भवति। अयं धातुः भ्वादिः भवति भवतः भवन्ति इति परस्मैपदी धातुरयम्। अतः ब्रह्मति ब्रह्मति इति ब्रह्म ब्रह्मति इति ब्रह्मा इति भवति। अयं धातुः सेट्कः। अतः अस्य ब्रह्मशब्दस्य अर्थः सम्यक् ज्ञातव्यः। सम्यक् विचार्य सन्दर्भं दृष्ट्वा ब्रह्मशब्दस्य ये अर्थाः भवन्ति ते सर्वेपि अर्थाः ग्राह्याः इति मम परमपूज्याः श्री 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 सच्चिदानन्देन्द्र सरस्वती स्वामिपादाः मां पाठितवन्तः। विशेषतः वेदान्तेषु ब्रह्मशब्दस्य तत्त्वं तत्त्वदर्शिनः उपदेक्षन्ति ते ज्ञानं ज्ञानिनः तत्त्वदर्शिनः इत्यत्र भगवत्पादाः शङ्कराचार्याः लिखन्ति। तत् इति सर्वनाम तत् द्रष्टुं शीलं येषान्ते तत्त्वदर्शिनः ब्रह्मदर्शिनः। तत्र ब्रह्मशब्दस्य परं ब्रह्म इत्यर्थः स्वीकार्यः। एवं ब्रह्मशब्दस्य गीर्वाणभाषायाम् अनेके अर्थाः प्रसिद्धाः सन्ति। ते सर्वेपि अर्थाः ग्राह्याः इति उक्त्वा इमम् उपन्यासम् इदं प्रवचनम् अत्राहं सम्पन्नं करोमि। नमो नमः शङ्करपादुकाभ्याम्। ॐ शान्तिः शान्तिः शान्तिः।